श्रीगुरुभ्यो नमः शान्तं पद्मासनस्थं मणिवरमकुटं स्वर्णयज्ञोपवीतं दक्षे वेत्रेण युक्तं द्विधावरकरे योगदण्डं त्रिपुण्ड्रं नित्यं कल्याणवेषं भवतनुप्रतिपम् भस्मरुद्राक्षभूषं वन्दे शैवद्विजेन्द्रं वरमधुरकविं सुन्दरं भक्तमूर्तिम् अथ श्रीहालाहलसुन्दर अष्टोत्तरशतनामावलिः ॐ श्रीलज्ञातनुजाय नमः ॐ श्रीमते नमः श्रीहालाहलसुन्दराय नमः ॐ कमलालयनाथाख्याय नमः ॐ कमनीयभुजान्विताय नमः ॐ श्रीशरण्यपुरेशेन दत्तस्वर्णेष्टकामयाय नमः ॐ चञ्चत्काञ्चनताटङ्काय नमः ॐ आकर्णदीर्घलोचनाय नमः ॐ निगमागमतत्त्वज्ञाय नमः ॐ शास्त्रज्ञाय नमः ॐ निरुपद्रवाय नमः ॐ सनकादिमुनिध्येयाय नमः ॐ शम्भुशिष्याय नमः ॐ कृपाकराय नमः ॐ कोटिसूर्यप्रतीकाशाय नमः ॐ जितमन्मथविग्रहाय नमः ॐ पीताम्बरधराय नमः ॐ पूताय नमः ॐ विमलाय नमः ॐ वेत्रभृते नमः ॐ प्रभवे नमः निर्मलाय नमः ॐ पञ्चकृत्यज्ञाय नमः ॐ जगदानन्दकारकाय नमः चम्पकाशोकपुण्णाग मल्लिकादिविभूषिताय नमः ॐ वनारिताताय नमः ॐ श्रीसिंहपदाताय नमः ॐ विलासवते नमः ॐ गौरीशबलवद्दासाय नमः ॐ कस्तूरीतिलकोज्ज्वलाय नमः ॐ फालोत्कीर्णत्रिपुण्ड्राय नमः ॐ काञ्चनाभकलेबराय नमः ॐ कन्यालङ्कृतपार्श्वाय नमः ॐ वरवेशविभूषिताय नमः ॐ विप्रवेशमहादेव पदालङ्कृतमस्तकाय नमः ॐ कविराजकलानाथाय नमः ॐ शिवश्रीपादशेखराय नमः ॐ शिवादासाय नमः ॐ शिवाकाराय नमः ॐ शिवशासनपालकाय नमः ॐ ग्राहग्रस्तसुताह्वान दर्शितोत्कृष्टवैभवाय नमः ॐ जम्बूपुरोद्भवाय नमः ॐ सोमयाजिमारवरप्रदाय नमः ॐ शिवमित्राय नमः ॐ शिवकराय नमः ॐ शिवपार्श्वकृतास्पदाय नमः ॐ कमलालयवासाय नमः ॐ करुणानिधये नमः ॐ उज्ज्वलाय नमः ॐ आनीलकुन्तलधराय नमः ॐ वाग्मिने नमः ॐ वारिजलोचनाय नमः ॐ कपोलगर्भसंशोभिताम्बूलकबलोज्ज्वलाय नमः ॐ दीर्घनासापुटाय नमः ॐ श्रेष्ठाय नमः ॐ सुरवन्द्याय नमः ॐ जयप्रदाय नमः ॐ दृढचित्ताय नमः ॐ सागरिकानकक्षत सागरिकानकक्षतवक्त्रारविन्दचन्द्रमसे नमः ॐ विराजिताय नमः ॐ चेरमित्राय नमः ॐ मारशत्रवे नमः ॐ लोकवन्द्याय नमः ॐ जगद्गुरवे नमः ॐ मत्तमातङ्गगमणाय नमः ॐ धृतकल्हारचूषकाय नमः ॐ विद्रुमाभाधराय नमः ॐ शान्ताय नमः ॐ वक्षश्लक्ष्णगुणत्रयाय नमः ॐ लोकाध्यक्षाय नमः ॐ सुराध्यक्षाय नमः ॐ स्मयमानमुखाम्बुजाय नमः ॐ आजानुबाहवे नमः ॐ ॐशम्भुकरुणारसवर्धिताय नमः ं शिदर्शनसन्तुष्टाय नमः ॐ चिन्मयाय नमः ॐ आदिदेशिकाय नमः ॐ आरुढतुङ्गमातङ्गाय नमः ॐ चारुशृङ्गारभासुराय नमः ॐ चित्स्वरूपाय नमः ॐ चिदानन्दाय नमः ॐ चित्रवस्त्रधराय नमः ॐ महते नमः ॐ विदुषे नमः ॐ वेदविदे नमः ॐ अव्यक्ताय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ विद्युत्काञ्चनसङ्काशाय नमः ॐ सौन्दर्यामृतसागराय नमः ॐ सनालपद्महस्ताय नमः ॐ सर्वलक्षणलक्षिताय नमः ॐ कल्याणाय नमः ॐ करुणापूर्णाय नमः ॐ शैवसिद्धान्तदेशिकाय नमः ॐ नटेशदर्शनानन्दपुळकाङ्कितविग्रहाय नमः ॐ त्यागेशदर्शनानन्दजातबाष्पोदकाय नमः ॐ पराय नमः ॐ परात्पराय नमः ॐ पापहारिणे नमः ॐ शैवागमधुरन्धराय नमः ॐ उदारकीर्तये नमः ॐ उत्कृष्टाय नमः ॐ समर्थाय नमः ॐ सुजनाश्रयाय नमः ॐ सुमतये नमः ॐ सर्वविघ्नघ्नाय नमः ॐ तमोघ्नाय नमः ॐ सिद्धिदाय नमः ॐ शैलराजसुतानाथ दर्शनोत्सवसम्भ्रमाय नमः ॐ शृङ्खलासागरिकासमेत श्रीसुन्दरमूर्तये नमो नमः